नमो स्मन्ता सहस्रमूर्तये सहस्रपादाक्षिशिरो बाहवे सहस्रनाम्ने पुरुषाय शाश्वते युगधारिणे नमः वसुदे वसुतं देवम् कंसचाणोरमार्दनं देवकी परमानन्दं श्रीकृष्णं वन्दे जगद्गुरु श्रीगणेशाय नमः

सक्षुभयां तदीक्षते स आत्ममूलो तु मां परात्परः कालेन पञ्चद्वमितेषु कृत्स्नशो लोकेषु सु पाले सुच सर्वहेतुषु तमस्तदासीद्गहनां गभीरा यस्तस्य नयस्य विभुः न यस्य देवारिषयः पदं कोहति पुनर्को हति गन्तुमीरितुम् यथा नटस्य कृतभिर्विचिष्टतो दुर्त्यनोक्रमणः समापतु निद्रीक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गः सुसाधवः सरान्त्यलोकप्रथमव्रणं वने भूतात्मभूतास्तुदहमसमे गतिः न वेद्यते यस्य न

ब्रह्मणेऽनन्तशक्तये हरूपायोश्चर्यकर्मणि नमः नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्वेन प्रतिलभ्याय नैष्कर्मेण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञा नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषाय आत्ममूलाय मूल प्रकृतये नमः सर्वेन्द्रिय गुण दृष्टे सर्व प्रत्यय हेतवे नमः नमो नमस्तेखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्ना यमार्णवाय नमोपवर्गाय परायणाय गुणारणे सन्नचिदूष्णपाय तत्क्षोभवि स्फोर्जित मानसाय नैष्कर्म्यभावेन पिबर्जितागं नमस्करोमि प्रकाशायनमस्करोमि मादृप्रपन्नपशुप स विमोक्षणाय क्ताय भूरिकरुणाय सर्व स्वांशेन मनसे प्रतीत प्रत्यल्दृशे भगवते प्रियते नमस्ते औत्माप्तजात्मगृहविज्जने सुशक्ते य गुणसङ्गविवर्जिताय मोक्तात्मविश्व परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय हियं धर्मकामार्थ विमोक्तिकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वशिशोरात्यपि देहमव्ययां करोतु मेद हृदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थम् न्ति ये वै भगवत्प्रपन्नाः अतियद्भुतान्तसर्यतां सुमङ्गलम् वयन्त आनन्दशमोत्रमग्नाः तमाक्षरं ब्रह्मपरं परेश मव्यमाध्यात्मिकयोगम्याम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमेधे यस्य प्रमादयो देव वेदालोकाश्चाश्चाः यस्य ब्रह्मा दयो देव वेद लोकाश्चराचरः नाम रूप विधेदेन हल ब्याच कलया कृतः यथार्थ शोग्ने सबितोर व्यवस्थयो निरयान्ते सयान एव तथा यम गुणस प्रवाहो बुद्धिर्मन खानी शरीर सर्वा सवैन देवा सुरमा न स्त्री नो नुमानु गुणह कर्म न सन्न न सेध से शो जयताद सेशह जे हमिहा मोयाकि अनंत जिजी विशेना हमिहा मोयाकि अंतर्बहिश्च विदये भमोन्य इच्छामी कालेन यस्य विपलवस तस्य आत्मलोकावर्णस्य मोक्षम सोहं विश्वसितं विश्वं मस्य सोहं विश्वसितं विश्वं म विश्वं विश्ववेदसं विश्वात्मा नमजम् ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धृतकरमाणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगे सन्तं नतोऽस्म्यहं नमो नमस्तोभ्यमसैह्य वेद शक्तित्रयाय किलधिगुणाय प्रपन्नपालाय दुरान्तशक्तये करीन्द्रियाणामनवाप्यपात्मनि नायां वेदस्वमात्मानं यत्सत्याहं धिया

स्तोत्रान् निशम्य दिविजैः सह संस्कृ वद्भिः छन्दोमयेन गरुडेन समूह्यमान चक्रायुधोऽभ्यमदा सुयतो गजेन्द्रः सोऽन्तः शरश्रुबलेन गृहीत आतो दृष्ट्वा गुरुत्मनि हरिख उत्पात चक्रम् उत्क्षेप्य साम्बुजकरं गिरमाह कृत्सा नारायणाखिल भगवान् नमस्ते तं वीक्ष्य पीडितमजः सावतिर्य स्वग्राहमासु सहसृ कृपयो जहार ग्राधिपाटितमुखरिणा गजेन्द्रा सम्पश्यतां हरिरमो मुजतु